परमात्मन परमात्मन परम ब्रह्मा परम ब्रह्मा परा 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 जगत परा जगत परा ज्ञानानंद ज्ञानानंद ज्ञानमूर्ति ज्ञानमूर्ति सर्वज्ञ सर्वज्ञ अचिंत्य विग्रह विग्रह नित्यानंद नित्यानंद निराकार निराकार संसार संसार उदधितारक उदधितारक सत्यलोकादि सत्यलोकादि लोकस्थाः लोकस्थाः त्वत्स्वरूपम् स्वरूपम् कदाचन कदाचन न जानन्ति जानन्ति जनालोके जनालोके संसारवशवर्तिनः संसारवशवर्तिनः कोटिकोटि कोटिकोटि सहस्रेण सहस्रेण जन्मना जन्मना संसार संसार सागरात् सागरात् पारम् पारम् प्राप्तौ प्राप्तौ त्वां शरणं गतौ त्वां शरणं गतौ प्रार्थयाव त्वया विगृह्य च आवाम् प्राप्तौ यत् प्राप्तौ स्वः स्वः श्रीपते पदम् ब्रह्मादयोऽपि ब्रह्मादयोऽपि त्वल्लोकसदृशम् त्वल्लोकसदृशम् रत्नमन्दिरम् रत्नमन्दिरम् कल्पयित्वा कल्पयित्वा पदर्चायाम् पदर्चायाम् एकादशी एकादशी उत्सवम् चरेत् उत्सवम् चरेत् तदा पश्यन्ति तदा पश्यन्ति ये त्वां तु नमस्यन्ति च नमस्यन्ति च ये जनाः उत्तरद्वारमार्गेण प्रविशन्ति च ये हरे प्रविशन्ति च ये हरे वैकुण्ठम् वैकुण्ठम् इमम् प्राप्य इमम् प्राप्य मोदन्ताम् मोदन्ताम् नित्यसूरिवत् नित्यसूरिवत्